శ్రీ గాయత్రి అష్టకం పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి విప్రాలిసం సేవితాం नित्यानित्यविवेकदां स्मितमुखीं खण्डीन्दुभूषोज्ज्वलां ताम्बूलारुणभासमानवदनां मार्ताण्डमध्यस्थितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चननाम् जातीपङ्कज केतके कुवलयैः सम्पूजिताङ्घ्रिद्वयां तत्त्वार्थात्मिकवर्णपङ्क्तिसहितां तत्त्वार्थबुद्धिप्रदाम् प्राणायामपरायणैः बुधजनैः संसेव्यमानां शिवां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम् मञ्जीरध्वनिभिः समस्तजगतां मञ्जुत्वसंवर्धनीं विप्रेङ्खितवारिवारितमहारक्षोगणां मृण्मयीं जप्तुपु जप्तुः पापह रां जपासुमनिभां हंसेनसं शोभितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चननाम् काञ्चीचैलविभूषितां शिवमयीं मालार्थमालादिकान् बिभ्राणां परमेश्वरीं शरणदां मोहान्तबुद्धित्सिता भूरादित्रिपुरां त्रिलोकजननीम् अध्यात्मशाखानुतां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम् धातुर्गर्भकृशानुतापहर्णां सामात्मिकां सामगां सायङ्कालसुसेवितां स्वरमयीं दूर्वादळस्यामलाम् मातु दास्य विलोचनैकमति विलोचनैकमतिमत्खेटीन्द्रसंराजितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननाम् <coughs> सन्ध्यारागविचित्रवस्त्रविलसद्विप्रोत्तमैः सेवितां। सुमालिका सुविलसरत्नीन्दुकुम्भान्तरां राकाचन्द्रमुखीं रमापतिनुतां शङ्खादिभास्वत्करां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चननाम् वेणीभूषितमालकध्वनिकरैः भृङ्गैः सदा सोभितां <coughs> तत्त्वज्ञानरसायनज्ञ रसनासौध भ्रमभ्रामरीं नासालं सायन्तमत्स्येदिनीं गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां पादाब्जान्तररेणु कुङ्कुमलसत्फालज्जुरामावृतां रम्भाणाजविलोकनैकरसिकाम् वेदान्तबुद्धिप्रदाम् वीणा काहलरवां। देवैः कृतां सुंवतीं गायत्रीं हरिवल्लभां त्रिनयनां। ध्यायामि पञ्चाननाम् हत्यापान सुवर्णतस्कर महागुर्वङ्गनासङ्गमान् दोषाञ्चैलसमान् पुरन्दरसमाः सञ्चित्य सूर्योपमाः गायत्रीं श्रुतिमातुरेकमनसा सन्ध्यासुये भूसुरा जत्वा यान्ति परां मनुमिमं देव्याः परं वैदिकाः इति गायत्री अष्टकम्